श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यथार्था षट्जत्संज्ञामच्चित्तविजयाद्ययोः। वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यथार्था षट्जत्संज्ञामच्चित्तविजयाद्ययोः। द्रमिडोपनिषन्निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशत् स्म पादुकात्मा षटकोपस्वयमेव माननीयः। नियतं मणिपादुके दधानः समुनिस्ते षटकोप इत्यभिख्यां त्वदुपाश्रितपादजातवंशप्रतिपत्यै परमाततानरूपं मुनिना मणिपादुके त्वया च प्रतिताभ्यां षटकोपसंज्ञयैव द्वितयं सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः आकर्ण्यकर्णामृतमात्मवन्तो गाथा सहस्रं षटकोपसूरेः मञ्जुप्रणादां मणिपादुके त्वां तदेकनामानमनुस्मरन्ति यः सप्तपर्वव्यवधानतुङ्गां शेषत्वकाष्ठाम् अभजन्मुरारेः तस्यापि नामोद्वहनात् त्वयासौ लघूकृतो भूच्छटकोपसूरिः शय्यात्मना मधुरिपो रसिशेषभूता पादाश्रयेण च पुनर्द्विगुणीकृतं तत् भूयोऽपि भागवतशेषतया तदेव व्यङ्क्तुं पदावनि षठारिपदं बिभर्षि पद्येन देवि षटकोपमुनिस्तवासीत् तस्यापि नाम वहनान् मणिपादुके त्वं शेषी बभूव युवयोरपि शेषशायी शेषं त्वशेषमपि शेषपदे स्थितं वः विन्ध्यस्तम्भाद् अविहतगतेर्विश्वगाचान्तसिन्धोः कुम्भीसूनोरसुरकबलग्रासिनस्वैरभाषा नित्यं जाता षटरिपुतनोर्निष्पतन्ति मुखात्ते प्राचीनानां श्रुतिपरिषदां पादुके पूर्वगण्या षटकोप इति समाख्यातवरङ्गधुरीण पादुके युक्ता सूते सहस्रमेवं सूक्तिः स्वयमेव यन्मया भवति षटकोप इति समाख्यातवरङ्गधुरीण पादुके युक्ता सूते सहस्रमेवं सूक्तिः स्वयमेव यन्मया भवति इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्यापद्धतिः द्वितीया। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अस्मद्गुरुभ्यो नमः।